शोभालचन्द्रो गजाननः द्वादशैकानि नामानि या पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटश्चैव विघ्नस्तस्य न जायते शुक्लां वरदं देवं सशिवानं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नो प्रशान्तये अभिसिद्धार्थसिद्ध्यर्थं पूजतो यासुरासुरै शरवीरनृतस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति साममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि तदेव लग्नं स्वदिनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे गुरमस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजया येषामिन्द्रे पश्यामो निर्यस्तो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्ध्वानीतिरमतिरमो अनन्याः चिन्तयन्तो मामेव जनाः परुपासते तेषादित्यां वियुक्तानां योगं सेवं वहाम्यहम् अस्मते सकल कल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकारेषु त्र्यस्ति भुवनेश्वरः देवादिसन्दना सिद्धिं ब्रह्मैशान जनार्दनः विश्वेशं माधवं दण्डे दण्डपाणिं च भैरवम् वन्दे काशी गुहां गंगां भवानीर्मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटि समप्रभो निर्विघ्नं कुरु मे देवो सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरा सरस्वतीं प्रणम्यादौ सर्वकामार्थसिद्धये शुभकामार्थसिद्धये श्रीमन्महागणाधिपतये नमः। हाथ में कुछ अक्षर जल पैसा